क्रीडनात् आनन्दः। सुवर्णगिरिराज्यस्य शासकः रत्नपालः चतुरङ्गक्रीडायां तस्य विशेषाभिरुचिः। सर्वदा अपि अन्तिमविजयः तस्यैव। एवं यदा यदा जयः प्राप्यते तदा तदा विशेषानन्दम् अनुभवति स्म सः। विशेषतः तु यदा सुबुद्धिना सह प्रवृत्तायां क्रीडायां जयः प्राप्यते तदा तु अपरिमितः आनन्दः प्राप्यते स्म तेन। यतः राजा तं स्वसमानपटुं भावयति स्म। एकदा राजा सुबुद्धिना सह प्रवृत्तायां क्रीडायां पराजितः अभवत्। पराजयस्य रुचिः तेन ऐदम्प्राथम्येन आस्वादिता। पराजयम् असहमानः सः क्रोधेन दन्तान् कटकटायमानः उत्थाय क्रीडाफलकं क्षिप्त्वा अन्तःपुरं प्रति निर्गतवान्। अनन्तरदिने यदा क्रोधः पूर्णतः उपशान्तः तदा राजा आत्मनः व्यवहारस्य विषये पश्चात्तापम् अनुभूतवान्। सः सुबुद्धिम् आहूय खेदं प्रकटयन् क्षमां याचितवान्। पुनः तयोः चतुरङ्गक्रीडा आरब्धा। एतस्यां राज्ञः एव विजयः जातः। ततः तस्य मुखं विकसितम्। किन्तु द्वितीयपर्याये राज्ञः पराजयः जातः। एतस्मात् राज्ञा यद्यपि क्रोधः प्राप्तः तथापि तं व्यवहारेण अप्रदर्शयन् सः मौनेन उत्थाय अन्तःपुरं गतवान्। एतदनन्तरं बहुवारं सुबुद्धिना सह क्रीडाः प्रवृत्ताः। तासु राज्ञा अनेकवारं पराजयः प्राप्तः। अतः क्रीडायां राज्ञः आसक्तिः न्यूना जाता। तत्परिणामतः राजा नित्यव्यवहारे अपि तिरुत्साही जातः। राजकार्येषु अपि तेन औदासीन्यं दर्श्यते स्म। सदा तस्य मुखं म्लानं तिष्ठति स्म। निरन्तरपराजयतः राज्ञः मनः आघातितम् अस्ति इति चिन्तितवान् मन्त्री अनन्तरदिने प्रवृत्तायां क्रीडायाम् उद्देशपूर्वकं पराजयं प्राप्तवान्। एतस्मात् राज्ञः मुखं विकसितम्। राज्ञः मुखे प्रसन्नतां दृष्ट्वा मन्त्री अपि नितरां सन्तुष्टः। एतदनन्तरकाले प्रवृत्तासु सर्वासु क्रीडासु मन्त्री एव पराजितः भवति स्म। राजा रत्नपालः कानिचन दिनानि जयात् प्राप्तमाणात् आनन्दात् सुखम् अनुभवति स्म। किन्तु गच्छता कालेन सः आनन्दोऽपि दुर्बलः इति भावः तेन प्राप्तः। अतः सः पूर्वं यथा तथा इदानीं मन्त्रिणः पराजयात् विशेषानन्दं न प्राप्नोति स्म। अतः क्रीडायाम् एव तस्य निरासक्तिः जाता। गच्छता कालेन क्रीडा स्थगिता अपि तेन। महाराजस्य अनासक्तिप्रवृत्तिः मन्त्रिणी चिन्ताम् अजनयत्। सः किञ्चित् विचिन्त्य महाराजम् अवदत्, महाराज, प्रसिद्धः आनन्दनामकः चतुरङ्गपटुः सर्वेषु देशेषु अटित्वा सर्वत्र विजयं प्राप्य इदानीम् अस्मद्देशम् आगतवान् अस्ति। सः एतत् क्रीडासम्बन्धी मनोविज्ञानम् अपि जानाति इति श्रूयते। प्रसिद्धस्य चतुरङ्गपटोः भवतः एवम् अनासक्तिः किमर्थं जाता इति सः विमृश्य वक्तुम् अर्हेत् अपि। यदि भवतः अनुज्ञा स्यात् तर्हि अहं तम् अत्र आनयेयम् इति। महाराजेन मन्त्रिणः सूचना अनुमता। मन्त्री सुबुद्धिः आनन्दं राजस्थानं प्रति निमन्त्रितवान्। तस्य पुरतः राज्ञः समस्या विस्तरेण निवेदिता। सर्वं सावधानं श्रुत्वा आनन्दः राजानम् उक्तवान्, प्रभो, भवान् यदि मया सह एकवारं चतुरङ्गक्रीडां क्रीडेत् तर्हि प्रायः अहं भवतः समस्यायाः परिहारं ज्ञातुं वक्तुं च शक्नुयाम् इति। मन्त्रिणः उपस्थितौ आनन्दस्य महाराजस्य च चतुरङ्गक्रीडा व्यवस्थापिता। राजा पूर्णेन अवधानेन क्रीडागतिं निश्चिनोति स्म।
तस्यां क्रीडायाम् आनन्दः पराजितः अभवत्। एतस्मात् राजा नितरां सन्तुष्टः। आनन्दस्य पराजयात् यावत् आनन्दः प्राप्तः तावान् आनन्दः मन्त्रिणः पराजयात् न प्राप्तः आसीत् तेन। किन्तु एषः आनन्दः क्षणिकः आसीत्, यतः तदनन्तरकाले प्रवृत्तासु सर्वासु क्रीडासु महाराजस्य एव पराजयः जातः। अतः महाराजः पुनरपि हतोत्साहः जातः। क्रीडायां तस्य अभिरुचिः विनिष्टा। परिस्थितिं समीकर्तुम् इच्छन् मन्त्री राज्ञः प्रतिनिधित्वेन क्रीडानम् आरब्धवान्। अल्पप्रयत्नेन एव सः आनन्दं पराजितवान्। अनन्तरकाले प्रवृत्तासु सर्वासु क्रीडासु अपि मन्त्री एव जितवान्। तथापि सः न विशेषसन्तुष्टः, आनन्दश्च न खिन्नः। क्रीडासमाप्तेः अनन्तरम् आनन्दः महाराजम् अवदत्, यदि अनुज्ञा स्यात् तर्हि भवतः समस्यायाः परिहारोपायम् अहं वदेयम् इति। महाराजस्य अनुज्ञां प्राप्य सः अवदत्, सर्वासु अपि क्रीडासु क्रीडापटवः द्विप्रकारम् आनन्दं प्राप्तुम् अर्हन्ति। एकविधः तु आनन्दः प्रतिस्पर्धिनः पराजयात् प्राप्यते। अपरविधश्च आनन्दः क्रीडामनोभावस्य आश्रयात् प्राप्यते। जयपराजयविषये विशेषचिन्तनम् अकृत्वा क्रीडायां पूर्णमनसा प्रवर्तनम् एव क्रीडामनोभावः नाम। यः स्वजयात् आनन्दं प्राप्तुम् इच्छति सः सर्वदा अपि प्रतिस्पर्धिनः पराजयोपायम् एव चिन्तयन् भवति। क्रीडायां तस्य एकाग्रता विनश्यति। क्रीडायाम् अनवधानं यदा भवति तदा सन्देहास्पदं भवेत् एव। जयात् प्राप्यमाणः आनन्दः मद्यात् प्राप्यमाणेन सन्तोषेण तुल्यः। सः क्रीडातरस्य विवेकं नाशयति। अतः सः जयात् आनन्दं प्राप्य उन्मत्तः इव व्यवहरति। पराजयं प्राप्य च खेदगर्ते पतति अपि। क्रीडामनोभावनया क्रीडन् क्रीडापटुः तु क्रीडायाम् एव विशेषावधानवान् भवति। जयापराजयादिविषये न चिन्तयति सः। प्रतिस्पर्धनः क्रीडनशैलीं जागरूकतया अवलोकते सः। प्रतिस्पर्धिनः गुणांशाः के, अवगुणाः के इति चिन्तयन् सः स्वदौर्बल्यानां निवारणार्थं मार्गं चिन्तयति। पराजयात् सः हताशः न भवति। प्रतिस्पर्धी यदा जयं प्राप्नोति तदा एषः अपि तस्य आनन्दस्य सहभागी भवति। प्रतिस्पर्धिनं सहार्दम् अभिनन्द्य तस्य क्रीडाकौशलं प्रशंसति सः। अग्रे उत्साहेन जागरूकतया अधिककौशलेन च क्रीडितुं सिद्धः भवति सः। अतः तस्य योग्यता सर्वदा विकसिता भवति। भवतः औदासीन्यस्य रहस्यम् अपि अत्रैव निहितम् अस्ति। भवतः आनन्दः जयकेन्द्रितः भवति। यदा मन्त्री जयं प्राप्नोति तदा भवान् क्रुद्धः भवति स्म, खिन्नः वा। जयात् यः आनन्दः प्राप्यते तस्य अन्योऽपि स्वभावः अस्ति। पराजितः यदि दुःखितः, खिन्नः, म्लानमुखश्च भवति तर्हि विजयिनः महान् सन्तोषः भवति। यदि पराजितः पराजयानन्तरम् अपि खिन्नः म्लानमुखः वा न भवति, समभावं च वहति, तर्हि विजयिनः आनन्दः क्षणाभ्यन्तरे नश्यति। मन्त्री बहुवारं पराजयं प्राप्य अपि न खिद्यते स्म। प्रत्युतः भवतः आनन्दस्य सहभागी भवति स्म। अतः एव जयं प्राप्य अपि भवता उदासीनता प्राप्यते स्म। आनन्दः युक्तम् एव वदन् अस्ति। मम हृदये स्थितम् अन्धकारं दूरीकुर्वन् अस्ति सः। मम औदासीन्यस्य कारणम् अपि यथायोग्यं चिन्तितं तेन। इति चिन्तयन् महाराजः आनन्दस्य मनोविश्लेषणक्रमविषये नितरां सन्तुष्टः। एतस्य सर्वस्य श्रवणस्य अनन्तरं तस्य मनसि कश्चन प्रश्नः उदितः। सः अपृच्छत्, भवान् श्रेष्ठः क्रीडापटुः इत्यत्र नास्ति एव सन्देहः। तथापि प्रथमवारं भवता किमर्थं पराजयः प्राप्तः इति। तदा आनन्दः मन्दहासपूर्वकम् अवदत्,
महाराज, भवान् अपि श्रेष्ठः क्रीडापटुः एव। भवतः क्रीडनक्रमे न सन्ति दोषाः। माम् अपि पराजेतुं भवतः सामर्थ्यम् अस्ति एव। अतः मया प्रथमवारं पराजयः प्राप्तः, किन्तु अहं ततः निराशः न जातः। अहं भवतः क्रीडनकौशलं, क्रीडानीतिं च तावता अवगतवान् आसम्। अतः द्वितीयवारं क्रीडनसमये मया मम क्रीडनारीतिः परिवर्तिता। किन्तु भवता मम क्रीडनारीतिः जागरूकतया न परिरक्षिता। अतः भवतः क्रीडने परिष्कारः न जातः एव। ततश्च बहुवारं पराजयः प्राप्तः भवता इति। एतादृशं क्रीडापटुत्वं, मनोविश्लेषणकौशलं च कुतः प्राप्तं भवता इति कुतूहलेन पृष्टवान् महाराजः। आनन्दः मन्त्रिणं सुबुद्धिं दर्शयन्, एतत् सर्वं मया मम पितुः सकाशात् अधिगतं महाप्रभो। मम पिता न अन्यः अपि भवतः मन्त्री सुबुद्धिः एव इति विनयेन अवदत्। एतावत् उक्त्वा झटिति उत्थाय महाराजं साष्टाङ्गं प्रणम्य क्षमां याचितवान् आनन्दः। पुनरपि चतुरङ्गक्रीडायां महाराजस्य आसक्तिः उत्पन्ना। इदानीं जयपराजयविषये सः विशेषचिन्तनं न करोति। क्रीडामनोभावनया क्रीडन् सः सर्वदा आनन्दं प्राप्नोति। कथा समाप्ता।